हरिः ओम्। अथ श्रीगुरुगीता प्रारम्भः। श्रीगणेशाय नमः। श्रीसरस्वत्यै नमः। श्रीगुरुभ्यो नमः। अस्य श्रीगुरुगीतास्तोत्रमन्त्रस्य भगवान् सदाशिव ऋषिः नानाविधानि छन्दासि श्रीगुरुपरमात्मा देवता हं बीजं सह शक्तिः क्रों कीलकम् श्रीगुरुप्रसादसिद्ध्यर्थे जपे विनियोगः। अथ ध्यानम्। हंसाभ्याम् परिवृत्तपत्रकमलैर्दिव्यैर्जगत्कारणैर्विश्वोत्कीर्णमनेकदेहनिलयैः स्वच्छन्दमात्मेच्छया तद्योतम् पदशाम्भवम् दुचरणम् दीपाङ्कुरग्राहिणम् प्रत्यक्षाक्षरविग्रहम् गुरुपदम् ध्यायेद्विभुम् शाश्वतम्। मम चतुर्विधपुरुषार्थसिद्ध्यर्थे जपे विनियोगः। सूत उवाच कैलासशिखरीरम् मे भक्तिसन्धाननायकम् प्रणम्य पार्वती भक्त्या शङ्करम् पर्यपृच्छत। श्रीदेव्युवाच ॐ नमो देवदेवेश परात्पर जगद्गुरो सदाशिव महादेव गुरुदीक्षाम् प्रदेहि मे केन मार्गेण भो स्वामी न देहि ब्रह्ममयो भवेत् त्वम् कृपाम् कुरु मे स्वामिन् नमामि चरणौ तव। ईश्वर उवाच मम रूपासि देवि त्वम् त्वत्प्रीत्यर्थम् वदाम्यहम् लोकोपकारकप्रश्नो न केनापि कृतः पुरा दुर्लभम् त्रिषु लोकेषु तच्छृणुष्व वदाम्यहम् गुरुम् विना ब्रह्म नान्यत् सत्यम् सत्यम् वरानने। वेदशास्त्रपुराणानि इतिहासादिकानि च मन्त्रयन्त्रादिविद्याश्च स्मृतिरुच्चाटनादिकम् शैवशाक्तगमादीनि अन्यानि विविधानि च अपभ्रंशकराणीह जीवानाम् भ्रान्तचेतसाम्। यज्ञो व्रतम् तपोदानम् जपस्तीर्थम् तथैव च गुरुतत्त्वमविज्ञाय मूढास्ते चरते जनाः। गुरुबुद्ध्यात्मनो नान्यत् सत्यम् सत्यम् न संशयः तल्लभार्थम् प्रयत्नस्तु कर्तव्यो हि मनीषिभिः। गूढविद्या जगन्माया देहेजाज्ञानसम्भवा उदयः स्वप्रकाशेन गुरुशब्देन कथ्यते। सर्वपापविशुद्धात्मा श्रीगुरोः पादसेवनात् देहि ब्रह्म भवेद्यस्मात् तत्कृपार्थम् वदामि ते। गुरुपादाम्बुजम् स्मृत्वा जलम् शिरसि धारयेत् सर्वतीर्थावगाहस्य सम्प्राप्नोति फलम् नराः। शोषणम् पापपङ्कस्य दीपनम् ज्ञानतेजसाम् गुरुपादोदकम् सम्यक् संसारार्णवतारकम् अज्ञानमूलहरणम् जन्मकर्मनिवारणम् ज्ञानवैराग्यसिद्ध्यर्थम् गुरुपादोदकम् पिबेत्। गुरोः पादोदकम् पीत्वा गुरोरुच्छिष्टभोजनम् गुरुमूर्तिः सदा ध्यानम् गुरुमन्त्रम् सदा जपेत्। काशीक्षेत्रम् तन्निवासो जाह्नवीचरणोदकम् गुरुर्विश्वेश्वरः साक्षात् तारकम् ब्रह्मनिश्चितम्। गुरुः पादोदकम् यत्तु गयासौ सोक्षयो वटाः तीर्थराजः प्रयागश्च गुरुमूर्ते नमो नमः। गुरुमूर्तिम् स्मरेन्नित्यम् गुरुनाम सदा जपेत्
गुरोराज्ञाम् प्रकुर्वीत गुरोरन्यन्न भावयेत् गुरुवक्त्रस्थितम् ब्रह्म प्राप्यते तत्प्रसादतः गुरुर्ध्यानम् सदा कुर्यात् कुलस्त्री स्वपतेर्यथा स्वाश्रमम् च स्वजातिम् च स्वकीर्तिपुष्टिवर्धनम् ऐतत्सर्वम् परित्यज्य गुरोरन्यत् न भावयेत् अनन्याश्चिन्तयन्तो माम् सुलभम् परमम् पदम् तस्मात्सर्वप्रयत्नेन गुरोराराधनम् कुरु त्रैलोक्यस्फुटवक्तारो देवाद्यः सुरपन्नगाः गुरुवक्त्रस्थिता विद्या गुरुभक्त्या तु लभ्यते गुकारस्त्वन्धकारश्च ऋकारस्तेज उच्यते अज्ञानग्रासकम् ब्रह्म गुरुरेव न संशयाः गुकारः प्रथमो वर्णो मायादिगुणभासकाः ऋकारो द्वितीयो ब्रह्म मायाभ्रान्तिविनाशनम् एवम् गुरुपदम् श्रेष्ठम् देवानामपि दुर्लभम् हा हा हूः गणैश्चैव गन्धर्वैश्वप्रपूज्यते ध्रुवम् तेषाम् च सर्वेषाम् नास्ति तत्त्वम् गुरोः परम् आसनम् शयनम् वस्त्रम् भूषणम् वाहनादिकम् साधकेन प्रदातव्यम् गुरुसन्तोषकारकम् गुरोराराधनम् कार्यम् स्वजीवित्वम् निवेदयेत् कर्मणा मनसा वाचा नित्यमाराधयेत् गुरुम् दीर्घदण्डम् नमस्कृत्य निर्लज्जो गुरुसन्निधौ शरीरमिन्द्रियम् प्राणम् सद्गुरुभ्यो निवेदयेत् आत्मादारादिकम् सर्वम् सद्गुरुभ्यो निवेदयेत् कृमिकीटभस्मविष्टा दुर्गन्धिमलमूत्रकम् श्लेष्मरक्तम् त्वचामासम् वञ्जयन्नवरानने संसारवृक्षमारूढाः पतन्तो नरकार्णवे येन चैवोद्घृताः सर्वे तस्मै श्रीगुरुवे नमः गुरुर्ब्रह्मा गुरुर्विष्णुर्गुरुर्देवो महेश्वरः गुरुरेव परब्रह्म तस्मै श्रीगुरुवे नमः हेतवे जगतामेव संसारार्णवसेतवे प्रभवे सर्वविद्यानाम् शम्भवे गुरुवे नमः अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितम् येन तस्मै श्रीगुरुवे नमः त्वम् पिता त्वम् च मे माता त्वम् बन्धुस्त्वम् च देवता संसारप्रतिबोधार्थम् तस्मै श्रीगुरुवे नमः यत्सत्येन जगत्सत्यम् यत्प्रकाशेन भाति तत् यदानन्देन नन्दति तस्मै श्रीगुरुवे नमः यस्य स्थित्या सत्यमिदम् यद्भाति भानुरूपताः प्रियम् पुत्रादि यत्प्रीत्या तस्मै श्रीगुरुवे नमः येन चेतयते हीदम् चित्तम् चेतयतेनयम् जाग्रत्स्वप्नसुषुप्त्यादि तस्मै श्रीगुरुवे नमः यस्य ज्ञानादिदम् विश्वम् न दृश्यम् भिन्नभेदताः सदैकरूपरूपाय तस्मै श्रीगुरुवे नमः यस्यामतम् तस्य मतम् मतम् यस्य न भेदसः अनन्यभावभावाय तस्मै श्रीगुरुवे नमः यस्य कारणरूपस्य कार्यरूपेण भाति यत् कार्यकारणरूपाय तस्मै श्रीगुरुवे नमः
नानारूपमिदम् सर्वम् न केनाप्यास्ति भिन्नता कार्यकारणता चैव तस्मै श्रीगुरुवे नमः। यदन्ध्रीकमलद्वन्द्वम् द्वन्द्वतापनिवारकम् तारकम् सर्वदापदभ्यः श्रीगुरुम् प्रणमाम्यहम्। शिवे गुरुद्वे गुरुस्त्राता गुरौ गुरुद्वे शिवो न हि तस्मात्सर्वप्रयत्नेन श्रीगुरुम् शरणम् व्रजेत्। वन्दे गुरुपदद्वन्द्वम् वाङ्मनश्चित्तगोचरम् श्वेतरक्तप्रभाभिन्नम् शिवशक्त्यात्मकम् परम्। गुकारम् च गुणातीतम् ऋकारम् रूपवर्जितम् गुणातीतस्वरूपम् च यो दद्यात् स गुरुस्मृतः। अत्रिनेत्रः सर्वसाक्षी अचतुर्बाहुरच्युतः अचतुरवदनो ब्रह्मा श्रीगुरुः कथितप्रिये। अयम् मयाञ्जलिर्बद्धो दयासागरवृद्धये यदनुग्रहतो जन्तुश्चित्रसंसारमुक्तिभाक्। श्रीगुरोः परमम् रूपम् विवेकचक्षुषोऽमृतम् मन्दभाग्या न पश्यन्ति अन्धाः सूर्योदयम् यथा। श्रीनाथः चरणद्वन्द्वम् यस्याम् दिशि विराजते तस्यै दिशे नमस्कुर्याद्भक्त्या प्रतिदिनम् प्रिये। तस्यै दिशे सततमञ्जलिरेष आर्ये प्रक्षिपते मुखरितो मधुपैर्बुधैश्च। जागरति यत्र भगवान् गुरुचक्रवर्ती विश्वोदयप्रलयनाटकनित्यसाक्षी। श्रीनाथादिगुरुत्रयम् गणपतिम् पीठत्रयम् भैरवम् सिद्धौघम् वटुकत्रयम् वदयुगम् दूतित्रयम् शाम्भवम्। वीरेशाष्टचतुष्कषष्टिनवकम् वीरावली पञ्चकम् श्रीमन्मालिनी मन्त्रराजसहितम् वन्दे गुरोर्मण्डलम्। अभ्यस्तैः सकलैः सुदीर्घमनिलैर्व्याधिर्प्रदैर्दुष्करैः प्राणायामशतैरनैककरणैर्दुःखात्मकैर्दुर्जयैः यस्मिन्नभ्युदिते विनश्यति बलिवायुः स्वयम् तत्क्षणात् प्राप्तुम् तत्सहजम् स्वभावमनिशम् सेवध्यमेकम् गुरुम्। स्वदेशिकस्यैव शरीरचिन्तनम् भवेदनन्तस्य शरीरचिन्तनम् स्वदेशिकस्यैव च नाम कीर्तनम् भवेदनन्तस्य शिवस्य कीर्तनम्। यत्पादरेणुकनिका कापि संसारवारिघे सेतुबन्धायते नाथम् देशिकम् तमुपास्महे। यस्मादनुग्रहम् लब्ध्वा महज्ञानमुत्सृजेत् तस्मै श्रीदेशिकेन्द्राय नमश्चाभीष्टसिद्धये। पादाब्जम् सर्वसंसारदावानलविनाशकम् ब्रह्मरन्ध्रे सिताम्भोजमध्यस्थम् चन्द्रमण्डले अकठादित्रिरेखाब्जे सहस्रदलमण्डले हंसपार्श्वत्रिकोणे च स्मरेत्तन्मध्यगम् गुरुम्। सकलभुवनसृष्टिः कल्पिता शेषपुष्टिरनिखिलनिगमदृष्टिः सम्पदाम् व्यर्थदृष्टिः
अवगुणपरिमार्ष्टिस्तत्पदार्थैकदृष्टिर्भवगुणपरमेष्टिरमोक्षमार्गैकदृष्टिः सकलभुवनरङ्गस्थापनास्तम्भयष्टिः सकरुणरसवृष्टिस्तत्त्वमालासमष्टिः सकलसमयसृष्टिः सच्चिदानन्ददृष्टिरनिवसतु मयि नित्यम् श्रीगुरोर्दिव्यदृष्टिः अग्निशुद्धसमन्तात् ज्वालापरिचकाधिया मन्त्रराजमिमम् मन्ये अहर्निशम् पातु मृत्युताः तदेजति तन्नैजति तददूरे तत्समीपके तदनन्तरस्य सर्वस्य तदु सर्वस्य बाह्यतः अपूर्वाणाम् परम् नित्यम् स्वयम् ज्योतिर्निरामयम् विरजम् परमाकाशम् ध्रुवमानन्दमव्ययम् श्रुतिः प्रत्यक्षमौतीयमनुमानश्चतुष्टयम् यस्य चात्मतपो वेद देशिकम् च सदा स्मरन् मननम् यद्भवम् कार्यम् तद्वदामि महामते साधु त्वम् च मया दृष्ट्वा त्वयि तिष्ठति साम्प्रतम् अखण्डमण्डलाकारम् व्याप्तम् येन चराचरम् तत्पदम् दर्शितम् येन तस्मै श्रीगुरुवे नमः सर्वश्रुतिशिरोरत्नविराजितपदाम्बुजाः वेदान्ताम्बुजसूर्यो यस्तस्मै श्रीगुरुवे नमः यस्य स्मरणमात्रेण ज्ञानमुत्पद्यते स्वयम् य एव सर्वसम्प्राप्तिस्तस्मै श्रीगुरुवे नमः चैतन्यम् शाश्वतम् शान्तम् व्योमातीतम् निरञ्जनम् नादबिन्दुकलातीतम् तस्मै श्रीगुरुवे नमः स्थावरम् जङ्गमम् चैव तथा चैव चराचरम् व्याप्तम् येन जगत्सर्वम् तस्मै श्रीगुरुवे नमः ज्ञानशक्तिसमारूढस्तत्त्वमाला विभूषिताः भुक्तिमुक्तिर्प्रदाता यस्तस्मै श्रीगुरुवे नमः अनेकजन्मसम्प्राप्तसर्वकर्मविदाहिने स्वात्मज्ञानप्रभावेन तस्मै श्रीगुरुवे नमः न गुरोरधिकतत्त्वम् न गुरोरधिकम् तपाः तत्त्वम् ज्ञानात् परम् नास्ति तस्मै श्रीगुरुवे नमः मन्नाथः श्रीजगन्नाथो मद्गुरुः श्रीजगद्गुरुः ममात्मा सर्वभूतात्मा तस्मै श्रीगुरुवे नमः ध्यानमूलम् गुरोर्मूर्तिः पूजामूलम् गुरोः पदम् मन्त्रमूलम् गुरोर्वाक्यम् मोक्षमूलम् गुरोः कृपा गुरुरादिरनादिश्च गुरुः परमदैवतम् गुरोः परतरम् नास्ति तस्मै श्रीगुरुवे नमः सप्तसागरपर्यन्ततीर्थस्नानादिकम् फलम् गुरोरन्ध्रिपयो बिन्दुसहस्रांशेन दुर्लभम् हरौ रुष्टे गुरुस्त्राता गुरौ रुष्टेन कश्चन तस्मात्सर्वप्रयत्नेन श्रीगुरुम् शरणम् व्रजेत् गुरुरेव जगत्सर्वम् ब्रह्म विष्णु शिवात्मकम् गुरोः परतरम् नास्ति तस्मात् सम्पूजयेद्गुरुम्
ध्यानं विज्ञानसहितं लभते गुरुभक्तितः गुरोः परतरं नास्ति ध्येयोऽसौ गुरुमार्गिभिः यस्मात् परतरं नास्ति नेति नेतीति वै श्रुतिः मनसा वचसा चैव नित्यमाराधयेत् गुरुम् गुरोः कृपाप्रसादेन ब्रह्म विष्णु सदाशिवाः समर्थाः प्रभवादौ च कैवल्यं गुरुसेवया देवकिन्नरगन्धर्वाः पीतरो यक्षचारणाः मुनयोऽपि न जानन्ति गुरुशुश्रूषणे विधिम् महाहङ्कारगर्भेण तपोविद्याबलान्विताः संसारकुहरावर्ते घटयन्त्रे यथा घटाः न मुक्ता देवगन्धर्वाः पीतरो यक्षकिन्नराः ऋषयः सर्वसिद्धाश्च गुरुसेवापराङ्मुखाः ध्यानं शृणु महादेवी सर्वानन्दप्रदायकम् सर्वसौख्यकरं नित्यं भुक्तिमुक्तिविधायकम् श्रीमत्परब्रह्मगुरुं स्मरामि श्रीमत्परब्रह्मगुरुं वदामि श्रीमत्परब्रह्मगुरुं नमामि श्रीमत्परब्रह्मगुरुं भजामि ब्रह्मानन्दं परमसुखदं केवलं ज्ञानमूर्तिम् द्वन्द्वातीतं गगनसदृशं तत्त्वमस्यादिलक्ष्यम् एकं नित्यं विमलमचलं सर्वधी साक्षिभूतम् भावातीतं त्रिगुणरहितं सद्गुरुं तं नमामि नित्यं शुद्धं निराभासं निराकारं निरञ्जनं नित्यबोधं चिदानन्दं गुरुं ब्रह्म नमाम्यहम् रुधम्बुजे कर्णिकमध्यसंस्थे सिंहासने संस्थितदिव्यमूर्तिम् ध्यायेद्गुरुं चन्द्रकलाप्रकाशम् चित्पुस्तकाभीष्टवरं दधानम् श्वेताम्बरं श्वेतविलेपपुष्पम् मुक्ताविभूषम् मुदितं द्विनेत्रम् वामाङ्गपीठस्थितदिव्यशक्तिम् मन्दस्मितं सान्द्रकृपानिधानम् आनन्दमानन्दकरं प्रसन्नम् ज्ञानस्वरूपं निजबोधयुक्तम् योगीन्द्रमीड्यं भवरोगवैद्यम् श्रीमद्गुरुं नित्यमहं नमामि यस्मिन् सृष्टिस्थितिध्वंसनिग्रहानुग्रहात्मकम् कृत्यं पञ्चविधं शश्वद्भासते तं नमाम्यहम् प्रातः शिरसि शुक्लाब्जे द्विनेत्रं द्विभुजं गुरुं वराभययुतं शान्तं स्मरितं नामपूर्वकम् न गुरोरधिकं न गुरोरधिकं न गुरोरधिकं न गुरोरधिकम् शिवशासनतः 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 इदमेव शिवं त्विदमेव शिवं त्विदमेव शिवं त्विदमेव शिवम् मम शासनतो मम शासनतो मम शासनतो मम शासनताः ऐवं विधं गुरुं ध्यात्वा ज्ञानमुत्पद्यते स्वयं
तत्सद्गुरुप्रसादेन मुक्तोऽहमिति भावयेत्। गुरुदर्शितमार्गेण मनःशुद्धिम् तु कारयेत्, अनित्यम् खण्डयेत् सर्वम् यत्किञ्चिदात्मगोचरम्। ज्ञेयम् सर्वस्वरूपम् च ज्ञानम् च मन उच्यते, ज्ञानम् ज्ञेयसमम् कुर्यान्नान्यः पन्था द्वितीयकः। एवम् श्रुत्वा महादेवी गुरुनिन्दाम् करोति यः, स याति नरकम् घोरम् यावच्चन्द्रदिवाकरौ। यावत्कल्पान्तको देहस्तावदेव गुरुम् स्मरेत्, गुरुलोपो न कर्तव्यः स्वच्छन्दो यदि वा भवेत्। अहङ्कारेण न वक्तव्यम् प्राज्ञै शिष्यैकदण्डन, गुरुरग्रे न वक्तव्यम् असत्यम् कदाचन। गुरुम् त्वम् कृत्य हुं कृत्य गुरुम् निर्जित्य वादताः, अरण्ये निर्जले देशे स भवेत् ब्रह्मराक्षसाः। मुनिभिः पन्नगैर्वापि सुरैर्वा शापितो यदि, कालमृत्युभयाद्वापि गुरुरक्षति पार्वती। अशक्ता हि सुराध्याश्च अशक्ता मुनयस्तथा, गुरुशापेण ते शीघ्रम् क्षयम् यान्ति न संशयः। मन्त्रराजमिदम् देवी गुरुरित्यक्षरद्वयम्, स्मृतिवेदार्थवाक्येन गुरुः साक्षात् परम् पदम्। श्रुतिस्मृति अविज्ञाय केवलम् गुरुसेवकाः, ते वै सन्न्यासिनः प्रोक्ता इतरे वेषधारिणाः। नित्यम् ब्रह्म निराकारम् निर्गुणम् बोधयेत्परम्, सर्वम् ब्रह्म निराभासम् दीपो दीपान्तरम् यथा। गुरोः कृपाप्रसादेन आत्मा रामम् निरीक्षयेत्, अनेन गुरुमार्गेण स्वात्मज्ञानम् प्रवर्तते। आब्रह्मसम्भवर्यन्तम् परमात्मस्वरूपकम्, स्थावरम् जङ्गमम् चैव प्रणमामि जगन्मयम्। वन्देऽहम् सच्चिदानन्दम् भेदातीतम् सदा गुरुम्, नित्यम् पूर्णम् निराकारम् निर्गुणम् स्वात्मसंस्थितम्। परात्परतरम् ध्येयम् नित्यमानन्दकारकम्, हृदयाकाशमध्यस्थम् शुद्धस्फटिकसन्निभम्। स्फटिकप्रतिमारूपम् दृश्यते दर्पणे यथा, तथात्मानि चिदाकारमानन्दम् सोऽहमित्युत। अङ्गुष्टमात्रपुरुषम् ध्यायत्तश्चिन्मयम् हृदि, तत्र स्फुरति भावो यः शृणुतम् कथयाम्यहम्। अगोचरम् तथा गम्यम् नामरूपविवर्जितम्, निःशब्दम् तद्विजानीयात् स्वभावम् ब्रह्म पार्वती। यथा गन्धः स्वभावेन कर्पूरकुसुमादिषु शीतोष्णादिस्वभावेन, तथा ब्रह्म च शाश्वतम्। स्वयम् तथाविधो भूत्वा स्थातव्यम् यत्र कुत्रचित्, कीटभ्रमरवत्तत्र ध्यानम् भवति तादृशम्। गुरुध्यानम् तथा कृत्वा स्वयम् ब्रह्ममयो भवेत्,
पिण्डे पदे तथा रूपे मुक्तोऽसौ नात्र संशयः स्वयं सर्वमयो भूत्वा परं तत्त्वं विलोकयेत् परात् परतरं नान्यत् सर्वमेतन्निरालयम् तस्यावलोकनं प्राप्य सर्वसङ्गविवर्जितम् एकाकी निःस्पृह शान्ता स्थिष्टासीत् तत्प्रसादतः लब्धं वा धनलब्धं वा स्वल्पं वा बहुलं तथा निष्कामेनैव भोक्तव्यं सदा सन्तुष्टचेतसा सर्वज्ञपदमित्याहुर्देहि सर्वमयो बुधाः सदानन्दः सदा शान्तो रमते यत्र कुत्रचित् यत्रैव तिष्ठते सोऽपि सदेशः पुण्यभाजनम् मुक्तस्य लक्षणम् देवी तवाग्रे कथितम् मया उपदेशस्तथा देवी गुरुमार्गेण मुक्तिदाः गुरुभक्तिस्तथा ध्यानम् सकलम् तव कीर्तितम् अनेन यद्भवेत् कार्यम् तद्वदामि महामते लोकोपकारकम् देवी लौकिकम् तु न भावयेत् लौकिकात् कर्मणो यान्ति ज्ञानहीना भवार्णवम् ज्ञानी तु भावयेत् सर्वम् कर्म निष्कर्म यत्कृतम् इदम् तु भक्तिभावेन पठते शृणुते यदि लिखित्वा तत् प्रदातव्यम् दानम् दक्षिणया सह गुरुगीतात्मकम् देवी शुद्धतत्त्वम् मयोदितम् भवव्याधिविनाशार्थम् स्वयमेव जपेत् सदा गुरुगीताक्षरैकम् तु मन्त्रराजमिमम् जपेत् अन्ये च विविधा मन्त्राः कलाम् नार्हन्ति षोडशीम् अनन्दफलमाप्नोति गुरुगीता जपेन तु सर्वपापप्रशमनम् सर्वदारिद्र्यनाशनम् कालमृत्युभयहरम् सर्वसङ्कटनाशनम् यक्षराक्षसभूतानाम् चोरव्याघ्रभयापहम् महाव्याधिहरम् सर्वम् विभूतिसिद्धिदम् भवेत् अथवा मोहनम् वश्यम् स्वयमेव जपेत् सदा कूशैर्वा दुर्वया देवी आसने शुभ्रकम्बले उपविश्य ततो देवी जपेदेकाग्रमानसाः ध्येयम् शुक्लम् च शान्त्यर्थम् वश्ये रक्तासनम् प्रिये अभिचारे कृष्णवर्णम् च पीतवर्णम् धनागमे उत्तरे शान्तिकामस्तु वश्ये पूर्वमुखो जपेत् दक्षिणे मारणम् प्रोक्तम् पश्चिमे च धनागमाः मोहनम् सर्वभूतानाम् बन्धमोक्षकरम् भवेत् देवराजप्रियकरम् सर्वलोकवशम् भवेत् सर्वेषाम् स्तम्भनकरम् गुणानाम् च विवर्धनम् दुष्कर्मनाशनम् चैव सुकर्मसिद्धिदम् भवेत् असिद्धम् साधयेत् कार्यम् नवग्रहभयापहम् दुःस्वप्ननाशनम् चैव सुस्वप्नफलदायकम् सर्वशान्तिकरम् नित्यम् तथा वन्ध्यासुपुत्रदम् अवैधव्यकरम् स्त्रीणाम् सौभाग्यदायकम् सदा आयुरारोग्यमैश्वर्यपुत्रपौत्रप्रवर्धनम्
अकामतस्त्रीविद्वा जपान्मोक्षमवाप्नुयात् अवैधव्यम् स कामातु लभते चान्यजन्मनि सर्वदुःखभयम् विघ्नम् नाशयेच्छापहारकम् सर्वबाधाप्रशमनम् धर्मार्थकाममोक्षदम् यम् यम् चिन्तयते कामम् तम् तम् प्राप्नोति निश्चितम् कामितस्य कामधेनुः कल्पना कल्पपादपाः चिन्तामनिश्चिन्तितस्य सर्वमङ्गलकारकम् मोक्षहेतुरजपेन्नित्यम् मोक्षश्रियमवाप्नुयात् भोगकामोरपेद्यो वै तस्य कामफलप्रदम् जपेच्छाक्तश्च सौरश्च गाणपत्यश्च वैष्णव शैवश्च सिद्धिदम् देवी सत्यम् सत्यम् न संशयः अथ काम्यजपे स्थानम् कथयामि वरानने सागरे वासरितीरेऽथवा हरिहरालये शक्तिरेवालये गोष्ठे सर्वदेवालये शुभे वटे च धात्रिमूले वा मठे वृन्दावने तथा पवित्रे निर्मले स्थाने नित्यानुष्ठानतोऽपि वा निर्वदनेन मौनेन जपमेतम् समाचरेत् श्मशाने भयभूमौ तु वटमूलान्तिके तथा सिद्ध्यन्ति धौत्तरे मूले च्यूतवृक्षस्य सन्निधौ गुरुपुत्रो वरम् मूर्खस्तस्य सिद्ध्यन्ति नान्यथा शुभकर्माणि सर्वाणि दीक्षाव्रततपासि च संसारमलनाशार्थम् भवपाशनिवृत्तये गुरुगीताम् भासि स्नानम् तत्त्वज्ञः कुरुते सदा स एव च गुरुः साक्षात् सदा सद्ब्रह्मवित्तमाः तस्य स्थानानि सर्वाणि पवित्राणि न संशयः सर्वशुद्धः पवित्रोऽसौ स्वभावाद्यत्र तिष्ठति तत्र देवगणाः सर्वे क्षेत्रे पीठे वसन्ति आसनस्थः शयनो वा गच्छस्तिष्ठन् वदन्नपि अश्वारूढो गजारूढः सुप्तो वा जागृतोऽपि वा शुचिष्मांश्च सदा ज्ञानी गुरुगीता जपेन तु तस्य दर्शनमात्रेण पुनर्जन्म न विद्यते समुद्रे च यथा तोयम् क्षीरे क्षीरम् घृते घृतम् भिन्ने कुम्भे यथाकाशस्तथात्मा परमात्मनि तथैव ज्ञानी जीवात्मा परमात्मानि लीयते ऐक्येन रमते ज्ञानी यत्र तत्र दिवानिशम् एवं विधो महामुक्तः सर्वदा वर्तते बुधाः तस्य सर्वप्रयत्नेन भावभक्तिम् करोति यः सर्वसन्देहरहितो मुक्तो भवति पार्वती भुक्तिमुक्तिद्वयम् तस्य जिह्वाग्रे च सरस्वती अनेन प्राणिनः सर्वे गुरुगीता जपेन तु सर्वसिद्धिम् प्राप्नुवन्ति भुक्तिम् मुक्तिम् न संशयः सत्यम् सत्यम् पुनः सत्यम् धर्मम् साङ्ख्यम् मयोदितम् गुरुगीता समम् नास्ति सत्यम् सत्यम् वरानने एको देव एकधर्म एकनिष्ठा परम् तपाः गुरुः परतरम् नान्यन्नास्ति तत्त्वम् गुरुः परम् माता धन्या पिता धन्यो धन्यो वंशः कुलम् तथा धन्या च वसुधा देवी गुरुभक्ति
भक्तिः सुदुर्लभा शरीरमिन्द्रियम् प्राणश्चार्धः स्वजनबान्धवाः मातापिता कुलम् देवी गुरुरेव न संशयः आकल्पम् जन्मना कोट्या जपव्रततपक्रियाः तत्सर्वम् सफलम् देवी गुरु सन्तोषमात्रताः विद्यातपोबलेनैव बन्धभाग्याश्च ये नराः गुरुसेवाम् न कुर्वन्ति सत्यम् सत्यम् वरानने ब्रह्मविष्णुमहेशाश्च देवर्षिपितृकिन्नराः सिद्धचारणयक्षाश्च अन्येऽपि मुनयो जनाः गुरुभावः परम् तीर्थम् मन्यतीर्थम् निरर्थकम् सर्वतीर्थाश्रयम् देवी पादाङ्गुष्टम् प्रवर्तते जपेन जयमाप्नोति चानन्तफलमाप्नुयात् हीनकर्म त्यजन् सर्वम् स्थानानि चाधमानि च उग्रध्यानम् कुकुटस्थम् हीनकर्मफलप्रदम् गुरुगीताम् प्रयाणे वा सङ्ग्रामे रिपुसङ्कटे जपते जयमाप्नोति मरणे मुक्तिदायकम् सर्वकर्म च सर्वत्र गुरुपुत्रस्य सिद्ध्यति इदम् रहस्यम् नो वाच्यम् तवाग्रे कथितम् मया सुगोप्यम् च प्रयत्नेन मम त्वम् च प्रियात्विति स्वामी मुख्यगणेशादि विष्णवादीनाम् च पार्वती मनसापि न वक्तव्यम् सत्यम् सत्यम् वदाम्यहम् अतीव पक्वचित्ताय श्रद्धा भक्तियुताय च प्रव्यक्तव्यमिदम् देवी ममात्मासि सदा प्रिये अभक्ते वञ्चके धूर्ते पाखण्डे नास्तिके नरे मनसापि न वक्तव्या गुरुगीता कदाचन इति श्रीस्कन्दपुराणे उत्तरखण्डे ईश्वरपार्वतीसंवादे गुरुगीता समाप्ता। तत्सत् श्री सद्गुरुचरणपदकमलारविन्दार्पणमस्तु।